वयं जानीमः अस्माकं कीदृशम् इदानीम् अभिमानमस्ति, कीदृशम् इदानीं वातावरणमस्ति संस्कृतविषयकं वातावरणं प्रायः कुचक्रपूर्वकं नाशितमस्ति। तद् वातावरणं पुनः उत्तमं स्यात्, तदर्थम् अस्माभिः अधिकः प्रयत्नः करणीयः। एतद् अस्माकं दायित्वम् अस्ति। कस्य दायित्वम्? एकम् उदाहरणं वदामि चेत् अस्माकं दायित्वम् इत्युक्ते वयं सर्वे जानीमः, तथापि एकः राजा आसीत्, सः उद्घोषणां कृतवान्, प्रातः 4 वादने नगरस्य मध्यस्थाने एकं बृहद् पात्रं स्थापितवन्तः वयं सर्वे नगरजनाः स्वगृहात् एकं चषकं दुग्धम् आनीय स्थापयन्ति। तो यदा दिनेशः उत्थितवान् 3:30 वादने, अद्य तु दुग्धं स्थापनीयमस्ति, नगरस्य मध्ये एकं पात्रं स्थापितमस्ति, तत्र गत्वा दुग्धं स्थापनीयम्। अनन्तरं दिनेशः चिन्तितवान्, भाई साहब सहस्रशः जनाः सन्ति नगरे, सर्वे दुग्धम् एव आनयन्ति, अहम् एकं चषकं यदि जलं तत्र क्षिपामि चेत् दोषः नास्ति, कः ज्ञास्यति अहं दुग्धं न स्थापितवान्, जलं स्थापितवान्। अनन्तरम् अमोलमणि महोदयस्य समयः आगतः, सः चिन्तितवान्, अरे दिनेश जी, नारायण जी, अन्ये सर्वे तु दुग्धमेव स्थापयन्ति, अहं जलं नयामि चेत् को वा जानीयात्। नगरस्य सर्वे जनाः तथैव चिन्तितवन्तः। उदाहरणम् अस्माकं पुरतः अस्ति, तत्र दुग्धस्य एकमपि चषकं जनाः न स्थापितवन्तः, सर्वं जलमेव आगतम् आसीत्। अस्माकं दायित्वं खलु, अस्माकं दायित्वम्। अहं किञ्चित् न्यूनं करोमि चेत्, मित्राणि, संस्कृतविषये अस्माकं दायित्वं नास्ति, संस्कृतविषये मम दायित्वं, केवलम् अहमेव अस्मि, अपरः नास्ति संसारे अस्मिन् कोऽपि संस्कृतकार्यं कर्तुं। मम स्कन्धयोः एव संस्कृतदायित्वम् अस्ति, मया एव संस्कृतकार्यं करणीयं। तथा यदि चिन्तनं वयं कुर्मः चेदैव संस्कृतकार्यं भविष्यति, अन्यथा संस्कृतकार्यं भवितुं न शक्नोति। इदानीं व्यवसायावसराणां विषये चर्चा आसीत्। आर्मी मध्ये RTJCO, रिलीजियस् टीचर जूनियर कमीशन्ड ऑफिसर, आर्मी मध्ये कमीशन्ड ऑफिसर बहु उच्च पदं भवति, तत्र केवलं संस्कृतजनाः गन्तुं शक्नुवन्ति, अन्यः कोऽपि न गन्तुं शक्नोति। संस्कृतविषये व्यवसाय अवसराः न सन्ति, सामान्य विषये यत्र अवसराः सन्ति तत्र संस्कृतजनाः गन्तुं शक्नुवन्ति, अतिरिक्तरूपेण कुत्र गन्तुं शक्नुवन्ति तद्विषये वदन् अस्मि। केवलम् RTJCO निमित्तं केवलं संस्कृतजनाः गन्तुं शक्नुवन्ति, अन्यजनाः न गन्तुं, विशिष्टः अवसरः। इदानीम् एकम् इतोपि उदाहरणम् उपस्थापयितुम् इच्छामि। यदि मीडिया चैनल मध्ये कुत्रापि साक्षात्कारः अस्ति, हिंदी मीडिया चैनल मध्ये कुत्रापि साक्षात्कारः वर्तते, तत्र एकः तेलुगु जनः, एकः उत्कल जनः, एकः कन्नड जनः, एकः पंजाबी जनः, एकः संस्कृत जनः, एकः हिंदी जनः, 6 जनाः गच्छन्ति। मम प्रैक्टिकल अनुभवः अस्ति, चयनं संस्कृतजनस्य भविष्यति तत्र। कारणं किं? संस्कृतज्ञानाम् उच्चारणं स्पष्टं भवति, शुद्धं भवति, प्रभावपूर्णं तेषां शब्दावली भवति, अतः चयनं संस्कृतज्ञस्य भवति, अन्येषां न भवति। विशिष्टः अवसरः अस्ति संस्कृतज्ञानां कृते। अत्र इतोपि एकः IAS अस्ति, लाजपत् नगरे SDM अस्ति, पवन महोदयः, संस्कृत छात्रः, शास्त्रम् अधीत्य अत्र आगतवान्, IAS परीक्षां लिखितवान्। तथा वयम् अनुसन्धानपूर्वकं समाजस्य पुरतः यदि स्थापयामः चेत् बहु उत्तमं कर्तुं शक्नुमः। इदानीं केचन वदन्ति एते तु योगशास्त्रं वास्तुशास्त्रं नाशयन्तः भवन्ति। ये नाशयन्तः सन्ति ते संस्कृतज्ञाः न सन्ति। यः संस्कृतज्ञः योग क्षेत्रं स्वीकृतवान् सः इदानीं दुनिया का सबसे बड़ा बिजनेसमैन अस्ति। स्वामी रामदेवः संस्कृत शास्त्रं पठित्वा योग शास्त्रं चालयति। दुनिया का सबसे बड़ा बिजनेसमैन अस्ति, सबसे बड़ा योगी अस्ति रामदेवः। इदानीं विश्वे गृहे गृहे यदि योगः अस्ति, प्राचीनतमं शास्त्रम् अस्ति योगशास्त्रं, किन्तु मध्ये तस्य लोपः जातः। इदानीं पुनः जागरणं यदि केनापि कृतं चेत् रामदेव महोदयेन कृतम्। अङ्गीकुर्वन्ति खलु?
सः कारणभूतः, सः संस्कृत छात्रः, संस्कृतज्ञेषु तथा सामर्थ्यं भवति। इतोपि एकम् उदाहरणं, वास्तुशास्त्र विषये अस्माकं गृह निर्माणं किं किं कः कः विषयः अस्ति तद् विषये सम्यक् श्रुत्वा आगच्छन्तु। अत्र अहं प्रश्नान् पृच्छामि, असैन्मेंट जातम्, किमपि न कृतं, केवलं वार्ताः श्रुताः, तस्य श्रवण संस्कारः आगतः, अस्माकम् असैन्मेंट अपि जातमस्ति। कर्तुं शक्नुमः खलु? तथा अनुसन्धानं कृत्वा वयम् एतत् कर्तुं शक्नुमः। कुत्र कुत्र संस्कृतं श्रोतुम् अवसराः भवितुं शक्नुवन्ति तद्विषये अस्माकम् अनुसन्धानं भवेत्, तद्विषये छात्रान् बोधयामः चेत् वयम् एतत् साधयितुं शक्नुमः। द्वितीयं सोपानं भवति भाषणम्। प्रायः श्रोतुं तु अवसरान् वयं कल्पयितुं शक्नुमः, किन्तु सर्वेभ्यः छात्रेभ्यः वक्तुम् अवसराः दुर्लभाः एव भवन्ति कक्षायां। तथैव अस्ति खलु? दुर्लभाः अवसराः भवन्ति। तद्विषये अस्माभिः किञ्चित् धारणा परिवर्तनीया। प्रतिनित्यं सर्वान् न आवातुं शक्नुमः, किन्तु मध्ये मध्ये प्रतिनित्यं जनद्वयस्य, बालकद्वयस्य, बालकत्रयस्य असाइनमेंट दद्मः। पंचवाक्यानि भारतस्य ऐतिहासिक पृष्ठभूमि विषये, पंचवाक्यानि भारतस्य षोडश संस्काराणां विषये, पंचवाक्यानि भारतस्य संस्कृति विषये स्मृत्वा आगच्छतु। श्वः भवता अत्र आगत्य प्रस्तुतीकरणं करणीयम्। तथा असाइनमेंट वयं दातुं शक्नुमः। छात्रेभ्यः संभाषणस्य, भाषणस्य अवसरं दत्तवन्तः वयं। कुत्र कुत्र तादृशाः अवसराः भवन्ति? प्रार्थना सभायां छात्रान् योजयामः। एकं दिनं भवती वार्ताः विलिख्य आगच्छतु, भवती वार्तायाः प्रस्तुतीकरणं करिष्यति। अत्र एकं संस्कृतश्लोकं भवान् वदतु, तस्य भावार्थमपि वदतु, एतत् भवतः दायित्वं। क्रीडाङ्गणे यदा क्रीडाः भवन्ति, एकः छात्रः तस्य दायित्वं स्वीकुर्यात्। भवान् क्रीडाङ्गणे क्रीडा समये संस्कृत माध्यमेन क्रीडाः चालयतु, एकस्य दायित्वं। वयं सर्वान् तथा योजयितुं शक्नुमः। भवितुं शक्नोति खलु? इदानीं पर्यन्तं छात्राणां कृते भाषणस्य अवसराः नासन्, किन्तु किञ्चित् अस्माकं मानस परिवर्तनं जातम्। इदानीं तस्य कृते अवसराः सन्ति। तृतीयं सोपानं भवति पठनं। पठनं नाम वर्णज्ञानम्। आदौ वर्णज्ञानमेव भवति खलु? इदानीं यदा अहं शिक्षकः आसं विद्यालये, तदानीं मम चिन्तनम् आसीत्, षष्ठीकक्षायां छात्रः प्रविष्टः, एषः षष्ठीकक्षायाः बालः, एषः 11 वर्षीयः बालः, तथा मम चिन्तनम् आसीत्। एषः हिंदीं पठित्वा आगतवान् अस्ति, अतः संस्कृतं तु ज्ञास्यति। हिंदी संस्कृत बहन है ना आपस में, इसलिए जान ही जाएगा। अत्र इतोपि प्रसिद्धिः अस्ति, बिंदी लगन्ति संस्कृतं बनन्ति, तथापि प्रसिद्धिः वर्तते समाजे। अस्ति न वा मित्राणि? संस्कृतं हिंदी भगिनीवत् नास्ति। हिंदी यदि अस्माकं माता अस्ति चेत् संस्कृतम् अस्माकं मातामही अस्ति। सर्वासां भाषाणां जननी अस्ति, मातामही नानी अस्ति। मातामह्या सह, पितामह्या सह कोऽपि बालः सम्यक् यदि मैत्रीं करोति चेत् बहु अधिकं प्राप्नोति, स्नेहमपि बहु अधिकं प्राप्नोति, वस्तूनि अपि बहु अधिकं प्राप्नोति। खादितुम् अस्ति न वा? जिस नानी और दादी से बच्चे को प्रेम होता है, जिस नानी का जो बच्चा प्रिय होता है, वो नानी उस बच्चे को सर्वाधिक खाने की चीजें, सर्वाधिक प्रेम देती है कि नहीं देती है? हम अपने अपने घरों में देखते हैं। तत्कार्यम् अस्माभिः करणीयम्। संस्कृतेन छः बालानां मैत्री कारणीया, दोस्ती कारणीया। इदानीं बालाः, हो एषः संस्कृत शिक्षकः आगतवान्, 1 घंटा पकाएगा फिर चला जाएगा, हे भगवान बचाना इससे। प्रायः तथा चिंतनम् अस्ति, सुनाएगा ही सुनाएगा, तथा चिंतनं जायमानम् अस्ति। तद् अस्माभिः किञ्चित् परिवर्तनीयम्। गतिविधि माध्यमेन वयं पाठयामः, क्रीडा माध्यमेन। जनाः देवकार्यमेव करोति, यतोहि संस्कृतभाषा देवभाषा इति वयं जानीमः। तो संस्कृतकार्यम् इत्युक्ते देवकार्यमेव करोति। अतः भवन्तः तत् देवकार्यं कुर्वन्तः सन्ति, अतः भवन्तः प्रणम्याः वर्तन्ते। भवतः सर्वान् वारं वारं प्रणमामि।
द्वित्राः प्रश्नाः सन्ति मम मस्तिष्के तान् प्रश्नान् केवलं प्रष्टुम् इच्छामि।